ओ अथ सामवेदीय तलवकार शाखांतर्गत छांदोग्योपनिषत् अथ शांतिपाठः। ओम आप्यायन्तु ममांगानि वाक्प्राणश्चक्षुः श्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा मा ब्रह्म निराकरोत्। अनिराकरणमस्तु अनिराकरणं मे अस्तु तदात्मनि निरते यः उपनिषत्सु धर्माः ते मयि सन्तु ते मयि सन्तु। ओम शांति शांति शांतिः। अथ सामवेदीय अलवकार शाखांतर्गत छांदोग्योपनिषदि अष्टमोऽध्यायः। अथ प्रथमः खण्डः। ओम अथ यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरो अस्मिन् अन्तराकाशः तस्मिन् यदन्तः तदन्वेष्टव्यम् तद्वावविजिज्ञासितव्यम् इति तं चेत् ब्रूयुः। यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरो अस्मिन् अन्तराकाशः किं तद् अत्र विद्यते यत् अन्वेष्टव्यम् यद्वावविजिज्ञासितव्यम् इति सः ब्रूयात्। यावान् वा अयम् आकाशः तावान् एषो अन्तर्हृदय आकाशः उभे अस्मिन् द्यावा पृथिवी अन्तरेव समाहिते उभौ अग्निश्च वायुश्च सूर्याचन्द्रमसौ उभौ विद्युत् नक्षत्राणि यच्च अस्य इह अस्ति यच्च न अस्ति सर्वं तदस्मिन् समाहितम् इति तं चेत् ब्रूयुः। अस्मिंश्चेत् इदं ब्रह्मपुरे सर्वं समाहितं सर्वाणि च भूतानि सर्वे च कामाः यदा येनज्जरावाप्नोति प्रध्वंसते वा किं ततो अतिशिष्यत इति सः ब्रूयात् न अस्य जरया एतत् जीर्यते न वधेनास्य हन्यते एतत् सत्यं ब्रह्मपुरम् अस्मिन् कामाः समाहिताः एष आत्मा अपहत पाप्मा विजरो विमृत्युः विशोको विजिघत्सो अपिपासः सत्यकामः सत्यसङ्कल्पः यथा हि एव इह प्रजाः अन्वाविशन्ति यथा अनुशासनं यं यम् अन्तम् अभिकामाः भवन्ति यं जनपदं यं क्षेत्रभागं तं तम् एव उपजीवन्ति तत् यथा इह कर्मजितो लोकः क्षीयते एवं एव अमुत्र पुण्यजितो लोकः क्षीयते तद्यः इह आत्मानम् अननुविद्य व्रजन्ति एतांश्च सत्यान् कामान् तेषां सर्वेषु लोकेषु अकामचारो भवति। अथ यः इह आत्मानम् अनुविद्य व्रजन्ति एतांश्च सत्यान् कामान् तेषां सर्वेषु लोकेषु कामचारो भवति इति अष्टमाध्यायस्य प्रथमः खण्डः। अथ अष्टमाध्यायस्य द्वितीयः खण्डः। सः यदि पितृलोककामो भवति
संकल्पात् एव अस्य पितरः समुत्तिष्ठन्ति तेन पितृलोकेन संपन्नो महीयते। अथ यदि मातृलोककामो भवति संकल्पात् एव अस्य मातरः समुत्तिष्ठन्ति तेन मातृलोकेन संपन्नो महीयते। अथ यदि भ्रातृलोककामो भवति संकल्पात् एव अस्य भ्रातरः समुत्तिष्ठन्ति तेन भ्रातृलोकेन संपन्नो महीयते। अथ यदि श्वश्रुलोककामो भवति संकल्पात् एव अस्य श्वसारः समुत्तिष्ठन्ति तेन श्वश्रुलोकेन संपन्नो महीयते। अथ यदि सखिलोककामो भवति संकल्पात् एव अस्य सखायः समुत्तिष्ठन्ति तेन सखिलोकेन संपन्नो महीयते। अथ यदि गन्धमाल्यलोककामो भवति संकल्पात् एव अस्य गन्धमाल्ये समुत्तिष्ठतः तेन गन्धमाल्यलोकेन संपन्नो महीयते। अथ यदि अन्नपानलोककामो भवति संकल्पात् एव अस्य अन्नपाने समुत्तिष्ठतः तेन अन्नपानलोकेन संपन्नो महीयते। अथ यदि गीतवादित्रलोककामो भवति संकल्पात् एव अस्य गीतवादित्रे समुत्तिष्ठतः तेन गीतवादित्रलोकेन संपन्नो महीयते। अथ यदि स्त्रीलोककामो भवति संकल्पात् एव अस्य स्त्रियः समुत्तिष्ठन्ति तेन स्त्रीलोकेन संपन्नो महीयते। यं यम् अन्तम् अभिकामो भवति यं कामं कामयते सोऽस्य संकल्पात् एव समुत्तिष्ठति तेन संपन्नो महीयते। इति अष्टमाध्यायस्य द्वितीयः खण्डः। अथ अष्टमाध्यायस्य तृतीयः खण्डः। ते इमे सत्याः कामाः अनृताभिधानाः तेषागं सत्यानागं सदाम् अनृतम् अपिधानम् यो यो हि अस्य एतः प्रैति न तम् इह दर्शनाय लभते। अथ ये च अस्य इह जीवाः ये च प्रेताः यच्च अन्यत् इच्छन् न लभते सर्वं तद् अत्र गत्वा विन्दते। अत्र हि अस्य एते सत्याः कामाः अनृतापिधानाः तद् यथापि हिरण्यनिधिं निहितम् अक्षेत्रज्ञा उपरि उपरि संचरन्तो न विन्देयुः। एवम् एव इमाः सर्वाः प्रजाः अहरहर्गच्छन्त्यः एतं ब्रह्मलोकं न विन्दन्ति अनृतेन हि प्रत्यूढाः। सः वा एष आत्मा हृदि तस्य एतत् एव निरुक्तं हृदि अयम् इति तस्मात् हृदयम् अहरहर्वा एवं वित् स्वर्गं लोकम् एति। अथ यः एष सम्प्रसादः अस्मात् शरीरात् समुत्थाय परं ज्योतिः उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते एष आत्मा इति होवाच। एतत् अमृतम् अभयम् एतत् ब्रह्म इति तस्य वा एतस्य ब्रह्मणो नाम सत्यम् इति तानि वा एतानि त्रीणि अक्षराणि स ति यम् इति तद्यत् सत् तत् अमृतम्। अथ यत् ति तत् मर्त्यम्। अथ यत् यं तेन उभे यच्छति यत् अनेन उभे यच्छति तस्मात् यम् अहर्वा एवं वित् स्वर्गं लोकम् एति। इति अष्टमाध्यायस्य तृतीयः खण्डः। अथ अष्टमाध्यायस्य चतुर्थः खण्डः। अथ
यः आत्मा सः सेतुः विधृतिः येषां लोकानाम् असम्भेदाय न एतं सेतुम् अहोरात्रे तरतः न जरा न मृत्युः न शोकः न सुकृतं न दुष्कृतं सर्वे पाप्मानः अतो निवर्तन्ते अपहत पाप्मा हि एष ब्रह्मलोकः तस्माद्वा एतगं सेतुं तीर्त्वा अंधः सन् अनन्धो भवति विद्धः सन् अविद्धो भवति उपतापी सन् अनुपतापी भवति तस्मात् वा एतं सेतुं तीर्त्वा अपि नक्तम् अहः एव अभिनिष्पद्यते सकृद्विभातो हि एव एष ब्रह्मलोकः तद्यः एव एतं ब्रह्मलोकं ब्रह्मचर्येण अनुविन्दन्ति तेषाम् एव एष ब्रह्मलोकः तेषां सर्वेषु लोकेषु कामचारो भवति इति अष्टमाध्यायस्य चतुर्थः खण्डः। अथ अष्टमाध्यायस्य पञ्चमः खण्डः। अथ यत् यज्ञः इति आचक्षते ब्रह्मचर्यम् एव तद्ब्रह्मचर्येण हि एव यो ज्ञाता तं विन्दते। अथ यदिष्टम् इति आचक्षते ब्रह्मचर्यम् एव तत् ब्रह्मचर्येण हि एव इष्ट्वा आत्मानम् अनुविन्दते। अथ यत् सत्रायणम् इति आचक्षते ब्रह्मचर्यम् एव तद्ब्रह्मचर्येण हि एव सतः आत्मनः त्राणं विन्दते। अथ यन्मौनम् इति आचक्षते ब्रह्मचर्यम् एव तत् ब्रह्मचर्येण हि एव आत्मानम् अनुविद्य मनुते। अथ यत् अनाशकायनम् इति आचक्षते ब्रह्मचर्यम् एव तत् एष हि आत्मा न नश्यति यं ब्रह्मचर्येण अनुविन्दते। अथ यत् अरण्यायनम् इति आचक्षते ब्रह्मचर्यम् एव तत् अरः च हवैन्यः च अर्णवौ ब्रह्मलोके तृतीयस्याम् इतः दिवि तत् ऐरं मदीयगं सरः तत् अश्वत्थः सोमसवनः तत् अपराजिता पूः ब्रह्मणः प्रभुविमितं हिरण्मयम् तत् ये एव एतौ अरञ्च ण्यं च अर्णवौ ब्रह्मलोके ब्रह्मचर्येण अनुविन्दन्ति तेषाम् एव एष ब्रह्मलोकः तेषागं सर्वेषु लोकेषु कामचारो भवति इति अष्टमाध्यायस्य पञ्चमः खण्डः। अथ अष्टमाध्यायस्य षष्ठः खण्डः। अथ या एता हृदयस्य नाड्यः ताः पिङ्गलस्य अनिम्नः तिष्ठन्ति शुक्लस्य नीलस्य पीतस्य लोहितस्य इति असौ वा आदित्यः पिङ्गलः एष शुक्लः एष नीलः एष पीतः एष लोहितः तत् यथा महापथ आतत उभौ ग्रामौ गच्छति इमञ्च अमुञ्च एवम् एव एताः आदित्यस्य रश्मयः उभौ लोकौ गच्छन्ति इमञ्च अमुञ्च अमुष्मात् आदित्यात् प्रतायन्ते ताः आसु नाडीषु श्रुप्ता आभ्यो नाडीभ्यः प्रतायन्ते ते अमुष्मिन् आदित्ये श्रुप्ताः तत् यत्र एतत् सुप्तः समस्तः संप्रसन्नः स्वप्नं न विजानाति आसु तदा नाडीषु श्रुप्तो भवति तं न कश्चन पाप्मा स्पृशति तेजसा हि तदा संपन्नो भवति
अथ यत्र एतत् अबलिमानं नीतो भवति तम् अभितः आसीना आहुः जानासि माम् इति सः यावत् अस्मात् शरीरात् अनुत्क्रान्तो भवति तावत् जानाति अथ यत्र एतस्मात् शरीरात् उत्क्रामति अथ एतैः एव रश्मिभिः ऊर्ध्वम् आक्रमते सः ॐ इति वा होद्वामीयते सः यावत् क्षिप्येत् मनस्तावत् आदित्यं गच्छति एतद्वै खलु लोकद्वारं विदुषां प्रपदनं निरोधो अविदुषाम् तदेष श्लोकः शतञ्चैका च हृदयस्य नाड्यः तासामूर्धानम् अभिनिसृतैका तया ऊर्ध्वम् आयन् अमृतत्वमेति विश्वङ्गन्या उत्क्रमणे भवन्ति इति अष्टमाध्यायस्य षष्ठः खण्डः। अथ अष्टमाध्यायस्य सप्तमः खण्डः। यः आत्मा अपहत पाप्मा विजरो विमृत्युः विशोको विजिघत्सो अपिपासः सत्यकामः सत्यसङ्कल्पः सोऽन्वेष्टव्यः सः विजिज्ञासितव्यः सः सर्वांश्च लोकान् आप्नोति सर्वांश्च कामान् यः तम् आत्मानम् अनुविद्य विजानाति इतिह प्रजापतिः उवाच तत्ह उभये देवासुराः अनुबुबिधिरे तेह ऊचुः हन्त तम् आत्मानम् अन्विच्छामो यम् आत्मानम् अन्विष्य सर्वांश्च लोकान् आप्नोति सर्वागंश्च कामान् इति इन्द्रो ह एव देवानाम् अभिप्रव्राज विरोचनः असुराणां तौह असंविदानौ एव समित्पाणि प्रजापति सकाशम् आजग्मतुः तौह 32 वर्षाणि ब्रह्मचर्यम् ऊषतुः तौह प्रजापतिः उवाच किम् इच्छन्तौ अवास्तम् इति तौह ऊचतुः यः आत्मा अपहत पाप्मा विजरो विमृत्युः विशोको विजिगत्सः अपिपासः सत्यकामः सत्यसङ्कल्पः सोऽन्वेष्टव्यः सः विजिज्ञासितव्यः सः सर्वांश्च लोकान् आप्नोति सर्वांश्च कामान् यः तम् आत्मानम् अनुविद्य विजानाति इति भगवतो वचो वेदयन्ते तम् इच्छन्तौ अवास्तम् इति तौह प्रजापतिः उवाच यः एषः अक्षिणि पुरुषो दृश्यते एषः आत्मा इति होवाच एतत् अमृतम् अभयम् एतत् ब्रह्म इति अथ योऽयं भगवः अप्सु परिख्यायते यश्च अयम् आदर्शे कथमः एष इति एषः उ एव येषु सर्वेषु अन्तेषु परिख्यायते इति ह उवाच इति अष्टमाध्यायस्य सप्तमः खण्डः। अथ अष्टमाध्यायस्य अष्टमः खण्डः उदशराव आत्मानम् अवेक्ष्य यत् आत्मनो न विजानीतः तन्मे प्रब्रूतम् इति तौह उदशरावे अवेक्षाञ्चक्राते तौह प्रजापतिः उवाच किं पश्यत इति तौह ऊचतुः सर्वम् एव इदम् अवां भगवः आत्मानं पश्याव
आलोमभ्यः आनखेभ्यः प्रतिरूपम् इति। तौह प्रजापतिः उवाच साधु अलङ्कृतौ सुवसनौ परिष्कृतौ भूत्वा उदशरावे अवेक्षेथाम् इति। तौह साधु अलङ्कृतौ सुवसनौ परिष्कृतौ भूत्वा उदशरावे अवेक्षाञ्चक्राते। तौह प्रजापतिः उवाच किं पश्यथ इति। तौह ऊचतुः यथा एव इदम् आवां भगवः साधु अलङ्कृतौ सुवसनौ परिष्कृतौ स्व एवम् एव इमौ भगवः साधु अलङ्कृतौ सुवसनौ परिष्कृतौ इति। एष आत्मा इति होवाच एतत् अमृतम् अभयम् एतत् ब्रह्म इति। तौह शान्तहृदयौ प्रव्रजतुः तौह अन्वीक्ष्य प्रजापतिः उवाच अनुपलभ्य आत्मानम् अननुविद्य व्रजतो यतरः एतद् उपनिषदो भविष्यन्ति देवा वा असुरा वा ते परा भविष्यन्ति इति। सः शान्तहृदयः एव विरोचनो असुरान् जगाम। तेभ्यो हयेताम् उपनिषदं प्रोवाच आत्मा एव इह महय्य आत्मा परिचर्य आत्मानं एव इह महयन् आत्मानं परिचरन् उभौ लोकौ अवाप्नोति इमञ्च अमुञ्च इति। तस्मात् अपि अद्य इह अददानम् अश्रद्धदानम् अयजमानम् आहुः असुरो बत इति। असुराणां हि एषा उपनिषत् प्रेतस्य शरीरं भिक्षया वसनेन अलङ्कारेण इति संस्कुर्वन्ति एतेन हि अमुं लोकं जेष्यन्तो मन्यन्ते इति। अष्टमाध्यायस्य अष्टमः खण्डः। अथ अष्टमाध्यायस्य नवमः खण्डः। अथ इन्द्रः अप्राप्य एव देवान् एतद्भयं ददर्श यथा एव खलु अयम् अस्मिन् शरीरे साधु अलङ्कृतो भवति सुवसने सुवसनः परिष्कृते परिष्कृतः एवम् एव अयम् अस्मिन् अन्धे अन्धो भवति श्रामे श्रामः परिवृक्ने परिवृक्नः अस्य एव शरीरस्य नाशम् अन्वेष नश्यति न अहम् अत्र भोग्यं पश्यामि इति। सः समित्पाणिः पुनः येयाय तगंह प्रजापतिः उवाच भगवन् यत् शान्तहृदयः प्राव्राजीः सार्धं विरोचनेन किम् इच्छन् पुनरागमः इति। सः होवाच यथा एव खलु अयं भगवः अस्मिन् शरीरे साधु अलङ्कृतो भवति सुवसने सुवसनः परिष्कृते परिष्कृतः एवम् एव अयम् अस्मिन् अन्धे अन्धो भवति श्रामे श्रामः परिवृक्ने परिवृक्नः अस्य एव शरीरस्य नाशम् अन्वेष नश्यति नाहम् अत्र भोग्यं पश्यामि इति। एवम् एव एष भगवन् इति होवाच एतन्तु एव ते भूयो अनुव्याख्यास्यामि वसापराणि 32 वर्षाणि इति। सः पराणि 32 वर्षाणि उवास तस्मै होवाच इति। अष्टमाध्यायस्य नवमः खण्डः। अथ अष्टमाध्यायस्य दशमः खण्डः।
ये यः एष स्वप्ने महीयमानश्चरति एष आत्मा इति होवाच एतत् अमृतम् अभयम् एतद् ब्रह्म इति सः शान्तहृदयः प्रव्राज सः अप्राप्य एव देवान् एतद्भयं ददर्श तत् यदि अपीदगं शरीरम् अन्धं भवति आनन्दः सह भवति यदि श्रामम् अश्रामो न एव एषः अस्य दोषेण दुष्यति न वधेन अस्य हन्यते न अस्य श्राम्येण श्रामो घ्नति तु एव एनं विच्छादयन्ति इव अप्रियवेत्ता इव भवति अपिरोदिति इव नाहम् अत्र भोग्यं पश्यामि इति सह समित्पाणिः पुनः येयाय सगुंह प्रजापतिः उवाच अघवन् यत् शान्तहृदयः प्राव्राजीः किम् इच्छन् पुनरागमः इति सहोवाच तत् यदपि इदं भगवः शरीरम् अन्धं भवति आनन्दः स भवति यदि श्रामम् अश्रामो न एव एषः अस्य दोषेण दुष्यति न वधेन अस्य हन्यते न अस्य श्राम्येण श्रामो घ्नन्ति तु एव एनं विच्छादयन्ति इव अप्रियवेत्तैव भवति अपि रोदितीव नाहमत्र भोग्यं पश्यामि इति एवं एव एष मघवन् इति होवाच एतन्तु एव ते भूयो अनुव्याख्यास्यामि वसापराणि द्वात्रिंशतं वर्षाणि इति सः अपराणि द्वात्रिंशतं वर्षाणि उवाच तस्मै होवाच इति अष्टमाध्यायस्य दशमः खण्डः। अथ अष्टमाध्यायस्य एकादशः खण्डः। तद्यत्र एतत् सुप्तः समस्तः सम्प्रसन्नः स्वप्नं न विजानाति एष आत्मा इति होवाच एतत् अमृतम् अभयम् एतत् ब्रह्म इति सः शान्तहृदयः प्रव्राज सः अप्राप्य एव देवान् एतद्भयं ददर्श नाहं खलु अयम् एवगं सम्प्रत्यात्मानं जानाति अयम् अहम् अस्मि इति नो एव इमानि भूतानि विनाशम् एव अपीतो भवति नाहम् अत्र भोग्यं पश्यामि इति सह समित्पाणिः पुनः येयाय तं प्रजापतिः उवाच मघवन् यत् शान्तहृदयः प्राव्राजीः किम् इव इच्छन् पुनरागमः इति सः होवाच नाहं खलु अयं भगवः एवगं सम्प्रति आत्मानं जानाति अयम् अहम् अस्मीति नो एव इमानि भूतानि विनाशम् एव अपीतो भवति न अहम् अत्र भोग्यं पश्यामि इति एवम् एव एष मघवन् इति होवाच एतं तु एव ते भूयो अनुव्याख्यास्यामि नो एव अन्यत्र एतस्मात् वस अपराणि पञ्चवर्षाणि इति सः अपराणि पञ्चवर्षाणि उवास तानि एकशतकं सम्पेदुः एतत् यत् आहुः एकशतं ह वै वर्षाणि मघवान् प्रजापतौ ब्रह्मचर्यम् उवास तस्मै होवाच इति अष्टमाध्यायस्य एकादशः खण्डः। अथ अष्टमाध्यायस्य द्वादशः खण्डः। मघवन्
मत्यं वा इदगं शरीरम् आत्तं मृत्युना तत् अस्य अमृतस्य अशरीरस्य आत्मनो अधिष्ठानम् आत्तो वै सशरीरः प्रिय अप्रियाभ्यां नः वै सशरीरस्य सतः प्रियः अप्रिययोः अपहतिः अस्ति अशरीरं वाव सन्तं न प्रियाप्रिये स्पृशतः अशरीरो वायुः अभ्रं विद्युत् स्तनयित्नुः अशरीराणि एतानि तत् यथा एतानि अमुष्मात् आकाशात् समुत्थाय परं ज्योतिः उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यन्ते एवं एव एष सम्प्रसादो अस्मात् शरीरात् समुत्थाय परं ज्योतिः उपसम्पद्य स्वेन रूपेण अभिनिष्पद्यते सः उत्तमः पुरुषः सः तत्र पर्येति जक्षत् क्रीडन् रममाणः स्त्रीभिर्वा यानैर्वा ज्ञातिभिर्वा न उपजनगं स्मरन् इदं शरीरं सः यथा प्रयोग्य आचरणे युक्तः एवं एव अयम् अस्मिन् शरीरे प्राणो युक्तः अथ यत्र एतत् आकाशम् अनुविषन्नं चक्षुः सः चाक्षुषः पुरुषः दर्शनाय चक्षुः अथ यो वेद इदं जिघ्राणि इति सः आत्मा गन्धाय घ्राणम् अथ यो वेद इदम् अभिव्याहराणि इति सः आत्मा अभिव्याहाराय वाक् अथ यो वेद इदं शृण्वानि इति सः आत्मा श्रवणाय श्रोत्रम् अथ यो वेद इदं मन्वानि इति सः आत्मा मनोऽस्य दैवं चक्षुः स वा एष एतेन दैवेन चक्षुषा मनसा एतान् कामान् पश्यन् रमते यः एते ब्रह्मलोके तं वा एतं देवाः आत्मानम् उपासते तस्मात् तेषागं सर्वे च लोकाः आत्ताः सर्वे च कामाः सः सर्वांश्च लोकान् आप्नोति सर्वांश्च कामान् तम् आत्मानम् अनुविद्य विजानाति इतिह प्रजापतिः उवाच प्रजापतिः उवाच इति अष्टमाध्यायस्य 12 खण्डः अथ अष्टमाध्यायस्य 13 खण्डः श्यामात् शबलं प्रपद्ये शबलात् श्यामं प्रपद्ये अश्वः इव रोमाणि विधूय पापं चन्द्रः इव राहोर्मुखात् प्रमुच्य धूत्वा शरीरम् अकृतं कृतात्मा ब्रह्मलोकम् अभिसम्भवामि इति अथ इति अष्टमाध्यायस्य 13 खण्डः अथ अष्टमाध्यायस्य 14 खण्डः आकाशो ह वै नामरूपयोः निर्वहिता ते यदन्तरा तद्ब्रह्म तत् अमृतं सः आत्मा प्रजापतेः सभां वेश्म प्रपद्ये यशोऽहं भवामि ब्राह्मणानां यशो राज्ञां यशो विशां यशः अहम् अनुप्रापत्सि सः अहं यशसां यशः श्वेतम् अदत्कं श्वेतं लिन्दुमाभिगाम् इति अष्टमाध्यायस्य 14 खण्डः अष्टमाध्यायस्य 15 खण्डः ततः एतत् ब्रह्मा प्रजापतयः उवाच प्रजापतिः मनवे मनुः प्रजाभ्यः
आचार्यकुलात् वेदम् अधीत्य यथा विधानं गुरोः कर्म अतिशेषेण अभिसमावृत्य कुटुम्बे शुचौ देशे स्वाध्यायम् अधीयानो धार्मिकान् विदधत् आत्मनि सर्वेन्द्रियाणि सम्प्रतिष्ठाप्य अहिंसन् सर्वभूतानि अन्यत्र तीर्थेभ्यः स खलु एवं वर्तयन् यावत् आयुषं ब्रह्मलोकम् अभिसंपद्यते न च पुनरावर्तते न च पुनरावर्तते इति अष्टमाध्यायस्य पञ्चदशः खण्डः इति अष्टमोऽध्यायः इति शान्तिपाठः। आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुः श्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा मा ब्रह्म निराकरोत् अनिराकरणमस्तु अनिराकरणं मे अस्तु तदात्मनि निरते यः उपनिषत्सु धर्माः ते मयि सन्तु ते मयि सन्तु। ओम शांति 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 इति सामवेदीय तल्वकार शाखांतर्गत छांदोग्योपनिषत् संपूर्ण 8 అధ్యాయములు 154 కాండలు 629 ఖండికలు కలిగిన సామవేదములోని తలవకార శాఖలో గల ఛాందోగ్యోపనిషత్తు సంపూర్ణమైనది. హరి ఓం తత్సత్. హరి ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఏతత్ సర్వం శ్రీ సద్గురు చరణారవిందార్పణమస్తు. స్వస్తి.